वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये नवमाह्निके तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य इति सूत्रद्वयं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य इति सूत्रद्वयमस्ति। अनयोः योगयोः किम् उदाहरणं? तस्मिन्निति सूत्रस्य किम् उदाहरणम्? अर्थात् कानि लक्ष्यानि वर्तन्ते तस्मादित्युत्तरस्य इत्यस्य कानि उदाहरणानि इति प्रश्नः। तत्र तस्मिन् इति सूत्रघटितानि, तस्मात् इति सूत्रघटितानि उदाहरणानि, इको यणचि इत्यादीनि उदाहरणानि इति बहुधा विचारः कृतः। द्वितीयः अंशः किं पुनः सामान्यं को वा विशेषः? यत्र तस्मिन् इत्युक्तौ सामान्यं, इको यनचि अचि हलि इत्युक्तौ विशेषः। सामान्यं निर्विशेषं न सामान्यम्। अतः इको यनचि एतादृशानि उदाहरणानि तस्मिन् तादृश पदघटितान्यपि उदाहरणानि इति निरूपितानि। तस्मिन् संदर्भे सामान्यं नाम किं, विशेषः नाम कः इति विचारः कृतः। तृतीयः अंशः किमर्थम् उपसर्गेण निर्देशः? निर्दिष्टे इति सोपसर्गः निर्देशः वर्तते। कुतः निर्देशः कृतः इति। चतुर्थः अंशः निर्दिष्टग्रहणम् आनन्तर्यार्थम् इति। निर्दिष्टग्रहणस्य अव्यवहितपूर्वस्य कार्यं यथा स्यात् इति प्रयोजनमुक्तम्। ततः किमर्थम् इदमुच्यते इति विचारोऽपि प्रवर्तते। पंचमः अंशः यत्र पंचमी निर्देशः वर्तते, सप्तमी निर्देशः वर्तते, उभय निर्देशस्थले कस्य बलवत्वम् इति विचार्य उभय निर्देशे पंचमी निर्देशः बलीयान् परत्वात् विप्रतिषेधे परं कार्यम् इत्युक्तम्। अन्तिमः अंशः अयुक्तोऽयं विप्रतिषेधः। अत्र विप्रतिषेधः नोपपद्यते। अतः परत्वात् पंचमी निर्देशस्य बलवत्वं न, किन्तु अनवकाशत्वात् पंचमी निर्देशस्य बलवत्वम् इति। एते अस्य पाठस्य मुख्याः अंशाः उपोद्घातः। तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य इति सूत्रद्वयं। तत्र तस्मिन्निति तस्मादिति इति शब्दः प्रयुक्तः। इति शब्दः किं करोति? स्वरूपार्थं बोधयति। नाम तस्मिन्निति इति करणेन तस्मिन् इति स्वरूपं गृह्यते, तस्मात् इति स्वरूपं गृह्यते। यदि स्वरूपस्यैव ग्रहणं स्यात् तर्हि यत्र तस्मिन् इति पदं वर्तते विधिसूत्रे, एवं तस्मादिति पदं वर्तते, तत्रैव अनयोः योगयोः प्रवृत्तिः स्यात्। तस्मिन्ननि च युष्माकास्माकौ तस्माच्च शोनः पुंसि तत्रैव स्यात् अथवा
अन्यत्रापि अनयोः प्रवृत्तिः भवति वा इति प्रश्नः आगतः। एवं स्थिते इको यनचि सप्तम्यन्त पदं वर्तते। उदस्तास्तम्भोः पूर्वस्य एतादृशानि पंचम्यन्त पदघटितानि विधिसूत्राणि वर्तन्ते। एतानि उदाहरणानि इत्युक्तं। तदानीं तत्र उच्यते यथा सप्तम्यन्त पदघटितानि इको यनचि इत्यादीनि उदाहरणानि एवं स्वरूपनिर्देशेन तद्घटितानि उदाहरणानि इति पक्षद्वयम् आगतं किल, परन्तु तस्मिन्निति स्वरूपनिर्देशेन तद्घटितानि उदाहरणानि इत्युक्तं केनचित्। तदानीं सिद्धान्ती वदति इको यनचि इत्यादीनि उदाहरणानि। तर्हि तस्मिन्ननि च युष्माकास्माकौ एतानि लक्ष्यानि न भवन्ति वा इत्युक्तौ एतान्यपि उदाहरणानि। अत्र तस्मिन् तस्मात् इति सप्तम्यन्तार्थक सर्वनाम्ना निर्देशः कृतः। सर्वनाम सामान्यवाची भवति, अर्थात् तदादीनां सर्वनाम्नाम् इत्युक्तौ तदादीनां बुद्धिस्तत्त्वबोधकत्वं वर्तते। एवञ्च यत्र पञ्चम्यर्थनिर्देशः यत्र सप्तम्यर्थनिर्देशः तत्र उभयोरपि उपस्थितिः। उभयोः नाम तस्मिन् तस्मात् अनयोः उभयोः। तत्र सामान्ये निर्दिष्टे विशेषाणामपि ग्रहणं वर्तते। तस्मिन् इति सामान्यं सर्वनाम्ना सामान्यमुच्यते। एवञ्च सामान्यं विशेषं विना नैव वर्तते, अतः उभयोरपि ग्रहणम् इत्युक्तम्। तस्मिन्निति निर्दिष्टे पूर्वस्य इति एकं परिभाषा सूत्रम्। तस्मादित्युत्तरस्य उभयत्रापि सर्वनाम्ना निर्देशः कृतः। बुद्धिस्तत्त्वबोधकत्वं सर्वनाम्नां, सर्वनामा च सामान्यवाची भवति। अतः बुद्धिस्तत्त्वं सामान्यं विशेषेष्वपि वर्तते। विशेषं विना सामान्यं नैव वर्तते। अतः सर्वे विशेषाः तस्मिन् तस्मात् अनयोः उदाहरणानि भवितुमर्हन्ति। विशेषं विना सामान्यं नैव वर्तते, अतः सामान्यमपि उदाहरणम्। ततः निर्दिष्टे सोपसर्गः निर्देशः कृतः। उपसर्गविशिष्टः धातुनिर्देशः अयं कुतः कृतः? निर्दिष्टे इति तस्य प्रयोजनं किम् इति विचारः। शब्दे सप्तम्या निर्दिष्टे पूर्वस्य कार्यं यथा स्यात्, नाम शब्दनिमित्तकं, न तु अर्थ अवधिकम् इति एवं रीत्या प्रयोजनम् उक्तं वर्तते। निर्दिष्टग्रहणम् आनन्तर्यार्थम् इति अन्ते समाधानम् उक्तम्। एते अंशाः पाठ्यांशे विव्रियन्ते। ततः यत्र उभयनिर्देशः वर्तते, गमो ह्रस्वादचि गमुन्नित्यं, तत्र सप्तम्यन्तनिर्देशः वर्तते, पञ्चम्यन्तनिर्देशोऽपि वर्तते। तर्हि तस्मादिति परिभाषा वा तस्मिन्निति परिभाषा प्रवर्तते वा इति। तस्मिन् सन्दर्भे उक्तं परत्वात् पंचमी निर्देशस्य बलवत्वम् इति। तस्मिन् सन्दर्भे विचारः प्रवृत्तः, अत्र विप्रतिषेधः अस्ति वा न वा, अयुक्तोऽयं विप्रतिषेधः इति विचारः पाठ्यांशे प्रवर्तते। तस्मिन्निति तस्मादिति इति सूत्रद्वयम्। तस्मिन् निर्दिष्टे पूर्वस्य इति नोक्तम्, तस्मात् उत्तरस्य इति नोक्तम्। इति करणं वर्तते सूत्रद्वयेपि। इति करणेन अर्थप्रदानकः शब्दः स्वरूपपदार्थकः। लोके गामानय, गोः
आनयनम् अर्थप्रधानकः शब्दः भवति परन्तु इतिकरणेन स्वरूपपदार्थकः स्वरूपमेव ग्राह्यम् इति तस्मिन्निति अर्थात् तस्मिन् इति शब्दस्वरूपं ग्राह्यं तस्मात् इति शब्दस्वरूपं ग्राह्यं यदि अनयोः शब्दस्वरूपयोः ग्रहणं स्यात् तर्हि यत्र विधिसूत्रे तस्मिन् तस्मात् इति पदं वर्तते कुत्र तस्मिन्ननि च युष्माकास्माकौ तस्मिन् इति सप्तम्यन्तं तस्मिन् इति पदं वर्तते तस्माच्छशो नः पुंसि तस्मात् इति वर्तते एवञ्च एतादृशस्थले एव एतत् सूत्रद्वयं प्रवर्तेत अत्रैव इदं सूत्रद्वयं प्रवर्तते अथवा अन्यत्रापि सूत्रद्वयं प्रवर्तते वा इति एतत् सर्वं मनसि निधाय पृच्छते किमुदाहरणम् इति भाष्ये एवम् आक्षेपः कृतः किमुदाहरणम् इति किमुदाहरणम् इत्युक्तौ उदाहरणं न जानाति जानाति परन्तु इको एनचि इति तत् उदाहरणं वा अथवा तस्मिन् इति पदघटितम् उदाहरणं वा इति समादधाति इको एनचि इत्यादिकं तस्मिन् इति निर्दिष्टे इत्यस्य उदाहरणभूतं द्व्यन्तरुपसर्गेभ्यः इत्यादिकम् उपसर्गेभ्यः पञ्चम्यन्तं पदं वर्तते एत्वं विधीयते द्वीपम् अन्तरीपम् एतादृशम् उदाहरणं भवति तस्मादित्यस्य शंका जायते यदि परिभाषा सूत्रद्वयं तस्मिन् ननि च तस्माच्छशो नः पुंसि इति स्वरूपनिर्देशस्थले एव प्रवृत्तिः स्यात् तर्हि भवतु तत्रैव पूर्वग्रहणं कुत्र तस्मिन् ननि च युष्माकास्माकौ तत्रैव पूर्वग्रहणं भवतु तस्माच्छशो नः पुंसि तत्रैव उत्तरग्रहणं भवतु तस्मिन् इति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य इति किमर्थं वैयर्ध्यापत्या सप्तमी पंचमी निर्दिष्ट मात्रं गृह्यते अर्थात् तस्मिन् इति स्वरूपस्य ग्रहणं नास्ति एवञ्च सप्तमी घटितम् अर्थात् सप्तम्यन्तं यत् तत् ग्राह्यं सप्तम्यन्तं तस्मिन् इति भवितुमर्हति एवं इको एनचि अचि तदपि भवितुमर्हति इदानीम् एतावता किमुक्तं सप्तम्यन्तं ग्राह्यं स्वरूपं नैव ग्राह्यम् इति तर्हि इको एनचि उदस्थास्तम्भोः अथवा द्व्यन्तरूपसर्गेभ्यः एतादृशानि उदाहरणानि भवितुमर्हन्ति इत्युक्तं तत् समाधानं निराक्रियते कथं निराक्रियते भाष्यवचनं पश्यन्तु एवं वर्तते अन्यथा जातीयकेन शब्देन निर्देशः क्रियते अन्यथा जातीयकः उदाह्रियते इति अन्यथा जातीयकेन शब्देन निर्देशः क्रियते अन्यथा जातीयकः उदाह्रियते अर्थात् अन्यथा जातीयकेन शब्देन तस्मिन् तस्मात् इति शब्देन निर्देशः कृतः अन्यथा जातीयकः उदाह्रियते इको एनचि द्व्यन्तरूपसर्गेभ्यः एतादृशम् उदाह्रियते कथं संगच्छते इति प्रश्नः अस्य वचनस्य को वार्थः इति ज्ञातव्यः कथमस्ति अन्यथा जातीयकेन इति प्रत्ययद्वयमस्ति थाल् प्रत्ययः एकः जातीयर् प्रत्ययः अन्यः स्वार्थे कः अत्र थाल् प्रकारवचने थाल् प्रत्ययः जातीयर् प्रत्ययोऽपि प्रकारवचने नाम प्रकारवद् वृत्तित्वम् अनेन बोध्यते थाल् प्रत्ययेन यो अर्थः बोध्यते
जातीयर्प्रत्ययेनापि स एव अर्थः बोध्यते। यथा हरिः तथा हरः एकम् उदाहरणं। यथा हरिः तथा हरः अर्थात् यत् प्रकारवान् हरिः तत् प्रकारवान् हरः इति किल बोधः उच्यते। एवमेव प्रकृतेपि अन्यथा इति थाल् प्रत्ययः अन्यप्रकारं प्राप्तवतः इति। अन्यथा अन्यथा इत्यस्य कथम् अर्थः वक्तव्यः, समन्वयः कथं कार्यः? इको एणचि स्वीकुर्मः। इको एणचि इति सूत्रघटकं पदम् अचि, अन्यः तदपेक्षया अन्यः। अन्यः यः सर्वनामत्वप्रकारवान् तच्छब्दः। अर्थात् इदानीम् अन्यथा इत्यनेन किं स्वीकृतं वर्तते? सर्वनाम स्वीकृतम् अन्यथा। अनन्तरं जातीयप्रत्ययः वर्तते। अन्यथा प्रकारौ पुनः प्रकारे प्रकारवचने जातीयप्रत्ययः। अन्यथा प्रकारौ अन्यथा प्रकारौ प्रकारविशेषौ स्मात् स्मिन्। एवञ्च अन्यथा प्रकारौ अन्यथा जातीयकः। अन्यथा जातीयकः नाम स्मात् स्मिन् घटितः तच्छब्दः। तस्मात् तस्मिन्। एवञ्च अन्यथा जातीयकेन शब्देन इत्युक्तौ तस्मात् तस्मिन् इति शब्दाभ्याम् अन्यथा जातीयकः उदाह्रियते। अन्यथा जातीयकेन शब्देन निर्देशः क्रियते। तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य इति निर्देशः कृतः। अन्यथा जातीयकेन शब्देन निर्देशः क्रियते इति कारणेन तन्निर्देशेन विहितं यत् कार्यं वर्तते तदेव ग्राह्यं। तस्माच्छशो नः पुंसि एतादृशमेव ग्राह्यं। तदपेक्षया अन्यथा जातीयकः इको एणचि। इको एणचि इत्यत्र तस्मादिति पदं नास्ति, तस्मिन्नित्यपि नास्ति। कथम् उदाह्रियते इति आक्षेपः कृतः। इदानीं पृच्छते किं तर्हि उदाहरणम्? अन्यथा जातीयकेन इति शङ्का कृता। तर्हि उदाहरणं किम् इत्युक्तौ तस्मिन्ननि च युष्माकास्माकौ तस्माच्छशो नः पुंसि एतादृशानि उदाहरणानि इत्युक्तम्। एवमुक्ते सिद्धान्ती समादधाति इदं चापि इको एणचि द्व्यन्तरुपसर्गेभ्यो अपईत् एतदपि उदाहरणं भवितुमर्हति इति। इको एणचि अत्र सप्तम्यन्त पदम् अचि, पञ्चम्यन्त पदं द्व्यन्तरुपसर्गेभ्यः एतादृशम्। तस्मिन् तस्मात् इति सर्वनाम्ना निर्देशः कृतः। कुत्र? परिभाषा सूत्रे। तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य इति सर्वनाम्ना निर्देशः। अर्थात् अनुकरण शब्दौ एतौ न भवतः। एतौ अनुकरण शब्दौ न, किन्तु तस्मिन् इत्यनेन सप्तम्यन्तं ग्राह्यं, तस्मादित्यनेन पञ्चम्यन्तं ग्राह्यम् इति कारणेन अयमर्थः लभ्यते। इति कारणेन सप्तम्यन्तार्थः पञ्चम्यन्तार्थः ग्राह्यः इति। एवञ्च यत्र यत्र सप्तम्यन्तार्थः यत्र यत्र पञ्चम्यन्तार्थः तत्र तत्र नाम तादृशार्थबोधकपदघटितानि यानि विधिसूत्राणि वर्तन्ते तत्र तत्र अनयोः परिभाषयोः उपस्थितिः भवति।
सर्वनामा च सामान्यवाची किल सर्वनामभिः सामान्यमुच्यते बुद्धिस्थ अर्थबोधकत्वं तत्र यदि सामान्यं निर्दिष्टं वर्तते तर्हि विशेषोऽपि निर्दिष्टः कुतः विशेषं विना सामान्यं न वर्तते अतः सामान्ये विशेषोऽपि वर्तते एवञ्च सर्वनाम्नां तदादीनां बुद्धिस्थार्थबोधकत्वम् एवं रीत्या तस्मिन् तस्मात् सामान्ये निर्दिष्टे विशेषस्यापि निर्दिष्टत्वेन सर्वे अस्याः परिभाषायाः अथवा अनयोः परिभाषयोः उदाहरणानि अर्थात् तस्मिन्ननि च तदपि उदाहरणं तस्माच्छशो नः पुंसि तादृशान्यपि उदाहरणानि सर्वे विशेषाः एवं सामान्यानि तस्माच्छशो नः पुंसि इति अत्र प्रश्नः क्रियते किं पुनः सामान्यं कः विशेषः इति लोके गौः सामान्यं कृष्णः कृष्णः गौः कृष्णः कृष्णवर्णः विशेषः भवति यत् परिच्छेद्यं वर्तते तत् सामान्यपदेन उच्यते परिच्छेदकं यत् कृष्णः इत्युक्तत्वेन अन्ये सर्वेपि निवर्त्यन्ते अतः अयं विशेषः व्यावर्तकः इति तस्मिन्निति सप्तम्यर्थस्य परिच्छेद्यत्वेन विवक्षा अतः सामान्यम् अचीत्यादेः परिच्छेदकत्वेन विवक्षा अतः तस्य विशेषत्वम् अचीत्यादेः विशेषत्वम् सप्तम्यर्थस्य परिच्छेद्यत्वेन तत् सामान्यं भवति सप्तम्यर्थः तस्मिन् इत्यत्रापि अस्ति अचि तत्रापि अस्ति एतादृश किमुक्तं गौः सामान्यं कृष्णः विशेषः इत्युक्तौ तत्र कृष्णः सामान्यं गौः विशेषः न भवति सर्वदा गौः परिच्छेद्यमेव कृष्णः विशेष एव वैपरीत्यं नास्ति वा इत्युक्तौ समाधीयते सामान्यं विशेषः भवति विशेषोऽपि सामान्यं भवति विवक्षैव कारणं तदानीम् आक्षिपति अव्यवस्था स्यात् किल इत्युक्तौ विवक्षातः सामान्य विशेषौ प्रकल्प्यते इति एतत् सामान्यम् अयं विशेषः इति विवक्षया यदि गोः सामान्यत्वं विवक्ष्यते तर्हि तत्र प्रयोगः अन्यथा वर्तते यदि गोः विशेषत्वं विवक्ष्यते तत्र पदघटितप्रयोगः अन्यथा वर्तते एवञ्च इत्थं विवक्षातः पर्यायेण एकस्यैव सामान्यविशेषभावः सङ्गच्छते अर्थात् अत्र किमुक्तम् एकमेव सामान्यं विशेषोऽपि भवितुमर्हति इति एवं स्थिते अपरः वदति यौगपद्येनापि सामान्यविशेषभावः यौगपद्येन एकम् उदाहरणं पिता पुत्रवत् पिता पुत्रवत् पिता वर्तते पिता पुत्रवत् पुत्रं पति पुत्रं प्रति कश्चन चैत्रः देवदत्तः यज्ञदत्तः यज्ञदत्तः देवदत्तः चैत्रः चैत्रः पुत्रः देवदत्तः पिता यज्ञदत्तः पितामहः इदानीं मध्ये देवदत्तः वर्तते देवदत्तः यदि यज्ञदत्तं स्वीकुर्मः तर्हि तद्दृष्ट्या अयं पुत्रः भवति यदि पुत्रं
चैत्रं स्वीकुर्मः अन्तिमं तर्हि तद्दृष्ट्या अयं पिता भवति नाम एकस्यैव यौगपद्येन पितृत्वं पुत्रत्वम् उभयमपि पराशरात्मजं वन्दे शुकतातं तपोनिधिं तत्रापि एक एव पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासः एक एव पराशरस्य पुत्रः भवति शुकस्य पिता भवति राजपुरुषाश्वः पुरुषस्य विशेषणत्वं विशेष्यत्वञ्च प्रकृते तस्मिन्ननि च युष्माकास्माकौ इत्यत्र खयादिनिरूपित सामान्यं तस्मिन्ननि च इत्यस्य एवं तस्मिन् इत्येतत् प्रति तस्यैव विशेष्यत्वं विशेषत्वं नाम एकस्य खयादिनिरूपित सामान्यत्वं वर्तते एवं तस्मिन् इत्येतत् दृष्ट्या विशेषत्वमपि वर्तते इति एवं रीत्या समन्वयः कृतः। इदानीं शङ्का क्रियते स्पष्टप्रतिपद्यर्थं सप्तमी निर्दिष्टे पूर्वस्य एवं वक्तुं शक्यते किल भवता विवक्षितं किं वर्तते यत्र सप्तम्यर्थः यत्र सप्तम्यन्तम् इति तर्हि तस्मिन् तत्र इति करणम् एतादृशं किमर्थं सप्तमी निर्दिष्टे पूर्वस्य पंचमी एवं रीत्या वक्तुं शक्यते कुतो न क्रियते इति समाधीयते तत्र भाष्यपङ्क्तिः एवं वर्तते एते खल्वपि नैर्देशिकानां वार्ततरकाः भवन्ति ये सर्वनाम्ना निर्देशाः क्रियन्ते एतैर्हि बहुतरकं व्याप्यते इति पश्यन्तु वचनस्य कीदृशं महत्त्वं वर्तते एते खल्वपि नैर्देशिकानां वार्ततरकाः भवन्ति नैर्देशिकानाम् इति वार्ततरकाः अत्रैव विशेषः वर्तते निर्देशः प्रयोजनं येषां ते नैर्देशिकाः ठञ् प्रत्ययः निर्देशः नाम ज्ञापनं ज्ञापनम् अर्थात् निर्देशः प्रयोजनं येषां ते नैर्देशिकाः नैर्देशिकानां निर्देश्यानाम् इत्यर्थः अन्येभ्यः इति पदम् अत्र अध्याह्रियते वार्ताः वार्ततरकाः इति पदम् वार्ताः इत्यस्य युक्ताः इत्यर्थः द्विवचन विभज्योपपदे अनेन सूत्रेण तरप् प्रत्ययः वार्ततर ततः स्वार्धे कप्रत्ययः वार्ततरकाः अस्य वचनस्य को वार्थः निर्देशानां मध्ये असर्वनामभ्यः सर्वनामशब्दाः युक्ताः बहवः वर्तन्ते परन्तु सर्वनामशब्दैः व्यवहारः अत्यन्तं महत्त्वपूर्णः भवति एतैर्हि नाम सर्वनामशब्दैः एतैर्हि बहुतरकं व्याप्यते बहुतरकम् अतिशयेन बहुत्र व्याप्यते तदर्थं तस्मिन्निति इति सर्वनाम्ना तस्मादिति सर्वनाम्ना निर्देशः कृतः सर्वनामशब्दप्रयोगस्य सर्वनाम्नां प्रयोगस्य तादृशं महत्त्वं वर्तते इति यदि सप्तमी निर्दिष्टे इत्युच्यते तर्हि जनेर्डः यत्र साक्षात् सप्तमी निर्दिष्टं वर्तते तत्रैव स्यात् अन्यत्र न स्यात् अयमपि एकः दोषः अतः सर्वनाम्ना निर्देश एव उचितः इति
इदानीम् अन्यः विषयः तस्मिन्निति निर्दिष्टे निर्दिष्टग्रहणं किमर्थं तस्मिन्निति पूर्वस्य इति भवतु इति प्रश्नः। समाधीयते शब्दे सप्तम्या निर्दिष्टे पूर्वस्य कार्यं यथा स्यात्। नाम शब्दनिमित्तकमेव ग्राह्यं न तु अर्थनिमित्तकं। शब्दे सप्तम्या निर्दिष्टे पूर्वस्य कार्यं यथा स्यात्। युको यणचि शब्दे सप्तम्या निर्दिष्टे अचि इति सप्तम्यन्त शब्देन निर्देशः कृतः। तत्र पूर्वस्य कार्यं यथा स्यात्। अजव्यवहित पूर्वस्य कार्यं यथा स्यात् अर्थात् शब्दरूपनिमित्तमेव ग्राह्यं। व्यावर्त्यं किं जनपदे लुप् जनपदे अत्र एतदपि सप्तम्यन्तं परन्तु जनपदरूपार्थस्य अवधित्वं कदाचित् सप्तमी निर्दिष्टत्वम् अत्रापि वर्तते जनपदे लुप्। तदानीं जनपदरूपस्यार्थस्य अवधित्वेन उपादानं मा भूत्। शब्दस्यैव अवधित्वम् अर्थस्य अवधित्वं मा भूत्। तदर्थं निर्दिष्टग्रहणं कृतं। नाम शब्दनिमित्तकमेव न तु अर्थनिमित्तकम् इति। किं गतमेतदुपसर्गेण इति पुनः आक्षेपः क्रियते। निर्दिष्टपदेन यादृशः अर्थः अपेक्ष्यते सः अर्थः उपसर्गवशात् लभ्यते वा अथवा निर्दिष्ट इति अधिकं पदं वर्तते अतः शब्दाधिक्यात् अर्धाधिक्यं वा उपसर्गवशात् अयमर्थः लभ्यते वा इति आक्षेपः कृतः। समाधीयते गतमित्याह इति वचनम्। उपसर्गः अमुमर्थं गमयति। निर्पूर्वक दिश धातुः निर् इति उपसर्गः अमुमर्थं गमयति। शब्दनिमित्तकं तदानीम् अव्यवहित पूर्वस्य इति। कथं गमयति? निर् बहिर्भावे वर्तते। निष्क्रान्तः देशात् निर्देशः। निर्देशः नाम बहिर्देशः इति। शब्दात् बहिर्देशः शब्दस्य शब्दात् बहिर्भूतः भवति। बहिर्भूतः शब्दात् शब्दः भवति। अर्थस्तु न भवति। बहिर्भूतः न भवति। एवञ्च उपसर्गवशात् अयमर्थः लभ्यते इत्युक्तम्। सप्तम्यन्तार्थे बहिर्भूते उपश्लिष्टस्य पूर्वस्य इति। सप्तम्यन्तार्थे बहिर्भूते उपश्लिष्टस्य पूर्वस्य इति। बहिर्भावः इत्युक्तौ कस्मात् इति अवध्याकाङ्क्षा जायते। तदानीं सूत्रोपात्तमेव स्वीकर्तुम् उचितं भवति। सूत्रोपात्तं शब्दात्मकं भवति। अतः अवधेः शब्दात्मकत्वे अवधिमानपि शब्द एव भवति। पूर्वं कथमुक्तं? पूर्वमित्युक्तौ इदानीमेव सप्तम्यन्तार्धे बहिर्भूते उपश्लिष्टस्य पूर्वस्य इति। अवधिः सूत्रोपात्तः ग्राह्यः। सूत्रोपात्तः अवधिः शब्दात्मकः। अवधेः शब्दात्मकत्वे अवधिमानपि शब्द एव भवति। अतः कः अर्थः लब्धः? शब्दे सप्तमी निर्दिष्टे पूर्वस्य। अतएव किमुच्यते? युको यणचि अज अव्यवहितस्य पूर्वस्य इकः इति। अतः जनपदे लुप्
इत्यादौ तत्र अर्थस्य अवधित्वेन ग्रहणं नास्ति इति। इदानीम् आक्षिप्यते निर्दिष्टग्रहणं किमर्थं, निर्दिष्टग्रहणस्य प्रयोजनं किम् इति। यदि अर्धव्यावृत्तिमात्रं निर्दिष्टग्रहणस्य प्रयोजनं, पूर्वं किमुक्तम्, अर्धव्यावृत्तिः शब्दनिमित्तकम्, यदि अर्धव्यावृत्तिमात्रं प्रयोजनं स्यात् तर्हि तस्मिन्निति शब्दे पूर्वस्य तदेव पर्याप्तं भवति, शब्दग्रहणमेव भवतु। तस्मिन्निति निर्दिष्टे एतादृश क्लेशः किमर्थः, तस्मिन्निति शब्दे पूर्वस्य साक्षात् शब्दग्रहणमेव भवतु, किमर्थं, निर्दिष्टग्रहणम् इति आक्षेपकस्य आशयः। समाधीयते निर्दिष्टग्रहणम् आनन्तर्यार्थम् इति। नाम आनन्तर्यमात्रे कार्यं यथा स्यात्, वर्णान्तरव्यवधाने न भूयात्। इको यनचि अजव्यवहित पूर्वस्यैव इकः यनादेशः, वर्णान्तरव्यवधाने तत्र यनादेशः न प्रवर्तते इति। अतएव एकम् उदाहरणं समिद्ध औ इति स्वीकुर्मः। समिद्ध औ अच् औकारः, तत्र अचः पूर्वः इत्युक्तौ इकारोऽपि भवितुमर्हति, व्यवधानेऽपि पूर्वत्वं वर्तते। तद्वारणाय निर्दिष्टग्रहणं कृतम्। अव्यवहितपूर्वत्वम्, अव्यवहितपूर्वत्वं समिध समिधौ इत्यत्र नास्ति। इदानीम् आक्षिप्यते किमर्थं पुनरिदमुच्यते, अर्थात् तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रं कुतः वक्तव्यं, तस्मादित्युत्तरस्य इति कुतः आरम्भणीयम् इति। एवम् आक्षेपे सति समादधाति नियमार्थोऽयम् आरम्भः इति भाष्यम्। नियमार्थः अयम् आरम्भः। तस्मिन् तस्मादिति पूर्वोत्तरयोः योगयोः अविशेषात् नियमार्थः अयम् आरम्भः इति। योगयोः, योगशब्दः भावसाधनः, तर्हि को अर्थः, सम्बन्धः अर्थः। पूर्वोत्तरयोः योगयोः इति अस्ति किल भाष्यं, पूर्वोत्तरयोः कर्मणि षष्ठी, कर्मत्वं कथं, सम्बन्धनिरूपितं कर्मत्वं पूर्वोत्तरयोः। एवञ्च पूर्वस्यापि कर्मत्वं वर्तते, परस्यापि सम्बन्धनिरूपितकर्मत्वं वर्तते। अर्थात् अविशेषेण इको यणचि, अविशेषेण पूर्वस्य कदाचित् कार्यं, कदाचित् परस्य, तदानीं नियमः क्रियते। किमिति, पूर्वस्यैव अथवा परस्यैव। यथा ग्रामाद्देवदत्तः, ग्रामाद्देवदत्तः, तदानीं संशयः भवति पूर्वः परो वा इति। सम्बन्धः औपश्लेषिक अधिकरणे सप्तमी किल, तदानीम् औपश्लेषिक अधिकरण सप्तमी इत्युक्तौ सम्बन्धः पूर्वेणापि भवति, एवं सम्बन्धः परेणापि भवति। एवं अनियम प्रसंगे नियमाय कल्पते। तिङ् अतिङ्गः, अतिङ्गन्तात् परं तिङन्तं निहन्यते। अत्रापि पूर्वः परो वा इति अनियमः प्रसज्यते। तर्हि परस्यैव अथवा पूर्वस्यैव इति नियमार्थं योगद्वयं कृतं वर्तते। अन्यः विशेषः, यत्र सप्तम्यन्तनिर्देशः वर्तते, पञ्चम्यन्तनिर्देशः वर्तते,
ngamo hraswadachi ngamunnityam achi iti saptamyantam vartate, ngamaha iti panchamyantam vartate. तत्र उभयनिर्देशे तस्मादित्युत्तरस्य तस्मिन् इति निर्दिष्टे पूर्वस्य अनयोः कस्याः प्रवृत्तिः इति शङ्का. तत्र किमुक्तं? विप्रतिषेधात् पंचमे निर्देशः इति. विप्रतिषेधे परं कार्यं, परत्वात् पंचमी निर्देशस्य बलवत्वम् इति. तस्य पंचमी निर्देशस्य बलवत्वे प्रयोजनमुच्यते. तास्यनुदात्तेन्निददुपदेशात् लसार्वधातुकम् अनुदात्तम् अन्विङोः इति. इदं सूत्रम्. तासेः अनुदात्तेतः ङिदुपदेशात् अकारान्तोपदेशाच्च परं लसार्वधातुकम् अनुदात्तं स्यात्. हृ इङ् एतौ वर्जयित्वा अत्र तास्यनुदात्तेन्निददुपदेशात् इति पंचम्यन्तम्, लसार्वधातुके इति सप्तम्यन्तम्. अत्र संशयः भवति, तास्यादिभ्यः परस्य लसार्वधातुकस्य वा अथवा लसार्वधातुके परतः तास्यादीनामिति वा इति संशयः. पंचमी निर्देशस्य बलवत्वेन तास्यादिभ्यः परस्य इति निर्णयः क्रियते. अन्यत् प्रयोजनं बहुर्लोपो भूच बहोः इति. बहोः परयोः इमेयसोः लोपः विधीयते. अनेनैव सूत्रेण बहोश्च भूरादेशः. उदाहरणं बहु शब्दः प्रध्वादित्वात् यमनिच् प्रत्ययः बहु अनन्तरं बहुशब्दस्य भूभावः प्रत्ययादेः इकारस्य लोपः भूमा अयमनयोः अतिशयेन बहुः भूमा इति. ईयसुन् प्रत्यये भूयान्. अत्र बहोः इति पंचमी, इष्टे मेयस्सु इति सप्तमी. संशयः जायते, बहोः उत्तरेषाम् इष्टे मेयसाम् इत्यर्थः वक्तव्यो वा अथवा इष्टे मेयस्सु बहोः इति संशयः. तर्हि पर्यायः क्वचित् तथा अर्थः, क्वचित् एवं रीत्या अर्थः. तर्हि पर्याय प्रसंगः. बहुशब्दस्य लोप भूभावौ पर्यायेण स्याताम्. अयं दोषः. अतः पंचमी निर्देशस्य बलवत्वम् इति. अन्यत् प्रयोजनं गोतोनित्. गोतः इति पंचमी, इतोत्सर्वनामस्थाने इति सूत्रात् सर्वनामस्थाने इति पदम् अनुवर्तते. सर्वनामस्थाने इति सप्तम्यन्तं भवति. गोतः परस्य सर्वनामस्थानस्य इति अर्थः वक्तव्यो वा अथवा सर्वनामस्थाने परतः गोतः इति वक्तव्यो वा इति. तदानीं विप्रतिषेधात् पंचमी निर्देशस्य बलवत्वेन गोतः परस्य सर्वनामस्थानस्य इति निर्णयः. अन्यत् प्रयोजनं रुदादिभ्यः सार्वधातुके इति. रुदादिभ्यः इति पंचमी, सार्वधातुके इति सप्तमी. अत्र पुनः संशयः, रुदादिभ्यः परस्य सार्वधातुकस्य इडागमो वा अथवा सार्वधातुके परतः रुदादीनाम् इति संशयः. संशये पंचमी निर्देशस्य बलवत्वं रुदादिभ्यः परस्य सार्वधातुकस्य इडागमः इति अर्थः फलति. अन्यत् प्रयोजनं आनेमुगीदासः प्रयोजनम् इत्युक्तं भाष्ये. ईदासः इति सूत्रं. तत्र आनेमुखित सूत्रात् आने इति पदम् अनुवर्तते. आने इति सप्तम्यन्तं भवति. ईदासः आसः इति पंचम्यन्तम्. आसः उत्तरस्य
ఆనస్య ఈకారో వా ఆనే పరతః ఆసః ఈత్వం వా ఇది సంశయః. సంశయే పర్యాయేణ ప్రసంగః. తదనీం పంచమీ నిర్దేశస్య బలవత్వ స్వీకారేణ ఆసః ఉత్తరస్య ఆనస్య ఈత్వం ఇది నిర్ణయః జాయతే. అన్యత్ ప్రయోజనం ఆమి సర్వనామ్నః సుటు సర్వేషాం. సర్వనామ్నః ఇది పంచమి, ఆమీతి సప్తమి. సర్వనామ్నః ఉత్తరస్య ఆమః సుడాగమో వా అథవా ఆమి పరతః సర్వనామ్నః సుడాగమో వా ఇది సంశయః. సర్వనామ్నః ఉత్తరస్య ఆమః సుడాగమః ఇది నిశ్చయః జాయతే. అన్యత్ ప్రయోజనం ఘేర్నితి ఆన్నద్యాః ఇత్యుక్తం. ఘేర్నితి ఆన్నద్యాః. ఆన్నద్యాః అంగస్య అధిక్రియతే పంచమ్యంతతయా విపరిణమ్యతే అంగాత్ తదంత విధిః ఞితి ఇత్యనువర్తతే. ఞితః ఇది షష్ట్యంతతయా విపరిణమ్యతే. ఏవం సూత్రార్థः కథం ఫలతి? నద్యంతాత్ పరేషాం ఞితాం ఆడాగమః ఇతి. అత్ర సూత్రే నద్యాః ఇది పంచమి, ఞితి ఇది సప్తమి. తర్హి పరిభాషా సూత్రద్వయం ప్రవర్తతి. నద్యాః ఉత్తరేషాం ఞితాం ఆడాగమః వా అథవా ఞిత్సు పరతః నద్యాః ఆడాగమో వా ఇది సంశయః. పంచమీ నిర్దేశస్య బలవత్వేన ఆప ఉత్తరస్య ఞితః ఇది నిశ్చయః జాయతే. అన్యదుదాహరణం యాడాపః. ఆపః ఇది పంచమి, ఞితీతి సప్తమి. ఆప ఉత్తరస్య ఞితః యాట్ ఇత్యర్థో వా ఞితి పరే ఆపః ఇత్యర్థో వా ఇది సంశయే పంచమీ నిర్దేశస్య బలవత్వేన ఆప ఉత్తరస్య ఞితః ఇది నిర్ణయః జాయతే. ngamo హ్రస్వాదచి ngమున్నిత్యం. ngమ ఇతి పంచమి, అచీతి సప్తమి. తర్హి ngమ ఉత్తరస్య అచః ngముట్ ఇది వక్తవ్యం వా అచి పరతః ngమః ఇది సంశయే ngమ ఉత్తరస్య అచః ఇది నిర్ణయః జాయతే. ఏతావత్ పర్యంతం కిముక్తం? యత్ర ఉభయ నిర్దేశः వర్తతే తత్ర ఉభయోః పరిభాషయోః ప్రవృత్తిః వర్తతే. తర్హి యది ఉభయోః ప్రవృత్తిః తర్హి ఉభయోః ప్రవృత్తిః స్వీకర్తుం నైవ శక్యతే. తస్యాః పరిభాషాయాः ప్రవృత్తిః इति निर्णेतव्यं वर्तते. तदानीं किमुक्तं? विप्रतिषेधे परं कार्यं. विप्रतिषेधात् अत्र तस्मादित्युत्तरस्य इति परिभाषा प्रवर्तते. अर्थात् पंचमी निर्देशस्य बलवत्वम् उक्तं. पंचमी निर्देशस्य बलवत्वे कः हेतुः उक्तः? विप्रतिषेधः. विप्रतिषेधात् परम् इत्युक्तम्. इदानीम् उच्यते अयुक्तोऽयं विप्रतिषेधः. प्रकृते तस्मात् तस्मिन् अनयोः विप्रतिषेधः नाम तुल्यबलविरोधः कुत्र अस्ति? नास्ति विप्रतिषेधः. सति विप्रतिषेधे परस्य बलवत्वं वक्तुं शक्यते. यदि विप्रतिषेधः नास्ति तर्हि बलवत्वं वक्तुं नैव शक्यते. प्रागुक्तेषु स्थलेषु तर्हि किं कार्यम् इत्युक्तौ यत्र यत्र सप्तमी निर्देशः वर्तते पंचमी निर्देशोऽपि वर्तते तत्र सप्तमी निर्देशस्य पूर्वार्थं वा उत्तरार्थं वा सावकाशत्वं दृश्यते. एवञ्च सप्तमी निर्देशस्य सावकाशत्वेन पंचमी निर्देशस्य अनवकाशत्वात् पंचमी निर्देशस्य बलवत्वम् अनवकाशत्वात् तस्मादित्युत्तरस्य इति परिभाषैव तत्र प्रवर्तते.
एवञ्च अयुक्तोऽयं विप्रतिषेधः इति सिद्धान्तितं। यदि विप्रतिषेधः स्वीक्रियेत तदानीं परत्वात् पंचमी निर्देशस्य बलवत्वं, नो चेत् अनवकाशत्वात् पंचमी निर्देशस्य बलवत्वम्।